व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इतिहामुपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इतिहामुपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः सर्वेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्रापि यत् सूत्रं वर्तते अणयोरनार्षयोर्गुरूपोत्तमयोः शङ्गोत्रे एतस्य व्याख्यानं चलति। अद्य तावत् तस्यां विचारपरम्परायाम् अत्र पुनरपि अग्रे विचारः प्रवर्तते। यतोहि एतस्मिन् सूत्रे पक्षद्वयं निर्धारितमस्ति। प्रथमः पक्षः यत् अणः इत्यस्य स्थाने इयम् इत्यस्य स्थाने शङ् इति आदेशः भवति। द्वितीयः पक्षः वर्तते अणः परस्य इयः परस्य शङ् इति प्रत्ययः भवति। प्रथमः पक्षः आदेशः, द्वितीयः पक्षः प्रत्ययः। तो ये प्रत्ययवादिनः सन्ति तत्र तेषां मते अयं दोषः अस्थानिवत्वे दोषः वृद्धिस्तेन प्राप्नोति औडुलोम्या शारलोम्या न चेदानीम् अर्थजर्तीयं लभ्यं वृद्धिर्मम भविष्यति स्वरो न इति तद् यथा अर्धं जरत्याः कामयन्ते अर्थं न इति। तात्पर्यमिदमस्ति चेत् शङ् इति प्रत्ययः उच्यते तर्हि अत्र अस्थानिद्भावः न स्यात्। अस्थानिवद्भावाभावात् अत्र वृद्धिर्न स्यात्। यतो यदा स्थानिद्भावः भवति तर्हि तत्र तद्धित् प्रत्ययम् आयाति। एवमेव तत्र णित्वम् इत्त्वं च आयाति। तेन तदिते श्वचामादेः इति सूत्रेण वृद्धौ सत्याम् औडुलोम्या शारलोम्या इति रूपं सिद्ध्यति। किन्तु यदा आदेशः क्रियते तर्हि स्थानिद्भावः सर्वं सिद्ध्यति। एतस्मिन् विषये उच्यते न चेदानीम् अर्थजर्तीयं लभ्यम्। अर्थजर्तीयं नाम यस्य कस्यचित् वस्तुनः अर्धभागः अर्धाधिकभागो वा तत्र दग्धः अपरः भागः अवशिष्टः नैव दग्धः तस्य कृते अर्धजरतीयम् इति उच्यते। यथा लोकभाषायाम् अधजला इत्युच्यते। अत्र मम मते किं भवति वृद्धिर्तु भविष्यति किन्तु अत्र स्वरः न स्यात्। नित्यादिर्नित्यम् इति सूत्रेण तत्र यः इय प्रत्ययान्तः सः अद्युदात्तः भवति, यः अण् प्रत्ययान्तः सः अन्तोदात्तः भवति। किन्तु यः शङ् प्रत्ययान्तः भवति तस्य अत्र सः स्वरः न भवति। अतः अत्र वृद्धिर्भविष्यति स्वरः न इति कृत्वा अत्र अर्धजर्तीयम् अर्थात् अर्धं कार्यं भवति। तद्यथा अर्धम जरत्याः काम्यन्ते अर्धम न।
जरत्याः अर्धं कामयन्ते, अर्धं जरत्याः कामयन्ते, अर्धं न कामयन्ते इति एतस्य तात्पर्यम्। एवं अर्धजरतीयम् इत्यस्य विषये अत्र कैयटः व्याख्याति मुखं न कामयन्ते अंगान्तरं तु जरत्याः कामयन्ते इति तात्पर्यम्। अर्थात मुख्यं स्थलं तत्र दग्धं न स्यात्, मुखे दग्धे सरि तर्हि सर्वनाशः इति कृत्वा मुखं दग्धं नास्ति, अन्यानि अंगानि तत्र दग्धानि सन्ति इति कृत्वा मुखं न कामयन्ते अंगान्तरं तु जरत्याः कामयन्ते इत्यर्थः इत्यस्य तात्पर्यम् आह। अच्छा, अर्धजरतीयम् इति विषये कथम अर्धजरतीयम् इति शब्दः निष्पत्ते इति विषये समासाच्च तद्विषयात् इत्यनेन छौ प्रत्ययः साधितः इति कैयटेन व्याख्यातम्। अत्र अर्धम इव जरतम इति अर्धजरतीयम् इवार्थे समासः। इवार्थ प्रत्यय इति इवार्थ द्वय निर्वाहाय जरति शब्दः अर्धान्तरे वर्तते। जरत्यार्धम इति जरति एवं एतस्य अर्धजरति इव इति अर्धजरतीयम्। अर्धशब्दश्च प्रत्यासत्या जरत्याः एव अर्थान्तरे तौ च कामना कामना लाक्षणिकौ एवं तादृश कामना अकामनादि सदृश वृद्ध्यादि कामना अकामना प्रयोज्य तज्जन्य प्रवृत्ति सदृशी तत्र प्रवृत्ति तस्य तात्पर्यं भवति। अत्र वस्तुतः यः दृष्टान्तः सः व्यतिरेक विषयकः दृष्टान्तः वर्तते, न तु अन्वय विषयकः। एवं एतस्मिन् विषये नागेशभट्टेनापि प्रतिपादितम्। अग्रे तावत् पुनः विचारः प्रवर्तते। ये आदेशवादिनः सन्ति, अर्थात अणयोः स्थाने शङ् इति आदेशः भवति इति यः सिद्धान्तः यस्य तस्य विषये उच्यते। त्वयाप्यत्र विशेषार्थं कर्तव्यं स्यात् विशेषम्। अर्थात त्वया आदेशवादिना अपि विशेषणार्थः अयं शङ् इति ङकारः अनुबन्धः करणीयः। को विशेषणेन अर्थः, अर्थात कुत्र अत्र एतस्य विशेषणार्थम एतस्य उच्चारणम् आवश्यकं वर्तते। उच्यते सिंहः सारणम् इति यत् सूत्रं वर्तते तत्र सिंहः इति एव रूपेण ग्रहणाय अत्र ङकारः अनुबन्धः आवश्यकः। अर्थात ङीत्करणस्य तत् किमपि प्रयोजनं नास्ति इति कृत्वा तादृशः व्यवहारः वर्तते। अग्रे तावत् अर्धः वार्तिकग्रन्थः वर्तते। अक्रियैव विशेषोऽत्र सानुबन्धो विशेषवान्। अक्रियैव मम विशेषः, अर्थात तत्र अक्रिया स्वरूपम विशेषः वर्तते। सानुबन्धस्तु विशेषवान् वर्तते। विशेषः अक्रियः। अक्रियः नाम यस्य संप्रसारणं वक्ष्यते तादृशः निरुबन्धकश्चायमेव ग्रहीष्यते। यथा अम्बष्ठ्याः पुत्र इत्यादौ तु शङ्गः सानुबन्धकत्वात् संप्रसारणं न भवति इत्यर्थः इति एतस्य तात्पर्यं वर्तते। अग्रे तावत् आदेशवादिनः कृते अत्र दोषः पाश्यायां ते कथं न स्यात् पाश्यापुत्रः इति अत्र प्रयोगः वर्तते। पाश्या इत्यत्र पाश्यापुत्र इत्यत्र कथं न भवति। अर्थात् अत्रापि शङ् वर्तते तर्हि अत्रापि अत्र संप्रसारणं स्यात्। यदि य प्रत्ययं विधाय यस्य संप्रसारणम् इत्युच्यते तदा पाशानां समूहः इति विग्रहे पाशादिभ्यो यः इति सूत्रेण यः पाश्यः इति रूपं भवति तर्हि यः प्रत्ययस्य पाश्यापतिः इत्यादौ संप्रसारण प्रसंगः स्यात्। अतः अत्र यस्य संप्रसारणम् इति न यस्य संप्रसारणम् इति सूत्रं न करणीयं भवति, अपितु शङ्गः संप्रसारणम् इत्येव सूत्रं क्रियते। एको मे स्यात् विशेषणम्। एकः मम विशेषणार्थः। त्वया पुनः द्वौ कर्तव्यौ, अर्थात एकः एव अनुबन्धः विशेषणार्थः। अत्र तु अनुबन्धद्वयं वर्तते। त्वया पुनर्द्वौ कर्तव्यौ इति विषये अत्र भाष्यकारः प्रतिपादयति। अथ एकस्मिन् न पिसति कः करिष्यते किञ्चातः अन्यस्मिन् सूत्रभेदः स्यात्।
यदि एताभ्याम अन्यः क्रियते अर्थात अत्र यह सूत्रम वर्तते अणियोरणार्चयो गुरुकोत्तमयोः शं गोत्र। तो अत्र शं इत्यस्य स्थाने कश्चन अन्यः अनुबन्धः कृतः स्यात् तर्हि अन्यस्मिन् अनुबन्धे कृते सति सूत्रभेदः स्यात् इति दोषः। यदि एताभ्याम अन्यः कृते सूत्रभेदः कृतः स्यात्। शिति लिंगं प्रसज्यते अथ शित क्रियते शित इति इकारः प्राप्नोति अर्थात अत्र शं इत्यत्र शित वर्तते। अतः अत्र शित कृते सति अत्र शित गौरादिभ्यश्च इति सूत्रेण अत्र ङेषः प्रसक्तिः स्यात्। शिति लिंगं प्रसज्यते उच्यते ङिति चेत् क्रियते दोषः स्यात्। अथेत ङित् क्रियते चेत् क्रियते इत्यत्र दोषः स्यात्। चेत् क्रियते धातुरेकाचो क्रिया संहारे यं इत्यनेन विहितः या यं वर्तते तो यंगः इति षकार से यंग इति तत्र कृते सति यंगः पूर्वाचार्य संज्ञा चेक्रियताम चेक्रियितम इत्यत्र दोषः स्यात्। अथ ङित् क्रियते चेक्रियते दोषः भवति लोलुया पुत्रः लोलुया पतिः इत्यत्र दोषः प्रसक्तिः स्यात् एव रूपेण कश्चन दोषः तत्र समागतः उच्यते व्यवधाना न दुष्यते अकारेण व्यहितत्वात् न दोषः संभवति। यतो हि तत्र अकारः वर्तते यङ् इत्यत्र धातुरेकाचो हलादे क्रियासंव्यवहारे यङ् इत्यत्र यः यकारः वर्तते य इति तत्र अकार सहितः अत्र अकारः गृह्यते तत्र अकारस्य व्यवधानात् तत्र दोषः भवति अकारेण व्यहितत्वात् न तत्र दोषः। अर्थात लोलूय इत्यत्र यगन्तात् अप्रत्ययात् इति अकार प्रत्यये सति अकारेण व्यवधानः भवति। एवं पुत्रपत्यो इति सप्तमी निर्देशात् अनन्तरस्य यगः सम्प्रसारेण भाव्यम् अनत्र भिन्नः यगः अत्र सम्प्रसारणेन क्रियते अयं यङ् यद्वर्तते तस्य सम्प्रसारणं न भवति। तत्र बाराह्य शब्दे टापा सह एकदेशस्य पूर्वं प्रति अन्तवद्भावात् उत्पत्त्यो अनन्तरः यङ् प्रत्ययः भवति इत्येव रूपेण अत्र नागेश कैयटेन अत्र समाहितम्। अग्रे तावत् कैयटः कथयति लोलीय इत्यत्र तु यगन्तात् अप्रत्ययात् अकार प्रत्यये कृते सति अतुलोप इति यङः अकारः लुप्यते तत्र टापि कृते सति एकादेशे च पुत्रपत्योरनन्तरो यङ् न भवति आकारेण व्यवधानात् इति सम्प्रसारणं तत्र न भवति एव रूपेण प्रतिपादितम्। अग्रे तावत् आदेशवादी यः वर्तते तस्य कृते कश्चन दोषः अत्र दीयते। योनन्तरो न धातुः स धातुरिति वर्तते धातुः इत्यस्य अनुवृत्तिर्भवति यश्च अत्र अनन्तरः अर्थात् अव्यवहितः वर्तते नासौ धातुः सः धातुः नास्ति यो धातुः सः अनन्तरः यश्च धातुः न असौ अनन्तरः यः धातुः सः अनन्तरः भवति न चेत् उभयतः साम्यम् उभयत्र प्रसज्यते न चेत उभयता साम्यम अर्थात यदा उभयत्र साम्यम वर्तते तदा उभयत्र प्राप्ति तत्र स्थलद्वये तस्य प्राप्ति भवतुमर्हति एवं तात्पर्यम् एतस्य प्रतिपादितं भगवता भाष्यकारेण। अत्र न चेत् उभयता साम्यम इत्यस्मात् पूर्वं यः वार्तिकग्रन्थः वर्तते न चेत् उभयता साम्यम् उभयत्र प्रसज्यते इतः पूर्वं यद्वार्ते योनन्तरः न धातुः सः तो योनन्तरः न धातुः सः इति प्रतीकमादाय कैयटः प्रतिपादयति यदा यङः सम्प्रसारणम् इति भवतः सूत्रं क्रियते अर्थात् स्यङः सम्प्रसारणम् इति न क्रियते तो दृढ धातुरनभ्यासस्य इत्यतः धातुग्रहणानुवृत्तौ सत्यां धातुना यङ् विशेष्यते तत्र पुत्रपत्योरनन्तरो यगन्तः यत् धातुः न सम्भवति सामर्थ्यात् यथा अधातोः अनन्तरस्य वाराही पुत्रः इति सम्प्रसारणं भवति। एवं लोलिया पुत्रः इति व्यवहितस्यापि धातुः स्यात् धातुत्वम् आनन्तर्यं च विशेषणम् आश्रितं तत्र एकस्य उभयासम्भवात् सामर्थ्यात् एकतर विशेषणात् उभयोरपि सम्प्रसारण प्रसंगः स्यात् इति कथनस्य आशयोनन्तरो न धातुः स धातुरिति वर्तते यश्च अत्र अनन्तरः
न असौ धातु इति रूपेण प्रतिपादितम्। न चेदुभयतया साम्यम् इति विषये भक्ति एकस्य यदा धर्मद्वयं न संभवति तदा अन्यतर रूपाश्रयणात् उभयोः साम्यात् कार्यप्राप्तिः। अन्यतर रूपाश्रयणात् अर्थात एकम रूपम आश्रियते अपर अत्र अन्य रूपम आश्रियते इति रूपेण उभयोः साम्यात् अत्र कार्यप्राप्ति बहुत रहती। अग्रे तावत् भाष्यकारः कथयति प्रत्ययवादिनः विषये यदि पुनः यङः धातुः विशेष्येत तत्र कः दोषः इति प्रश्नः। अर्थात यगन्तः यः धातुः एवं रूपेण तर्हि दोषः स्यात् न वा इति विषये उच्यते यङा विशेष्येत यदीह धातुर्यङ् धातुना वा यदि तुल्यमेतत् यद्येव यङा धातुर्विशेष्यते अथापि धातुना यङ् विशेष्यते तुल्यमेतत् भवति। अर्थात् जुसि च इत्यादौ अंगेन इकः विशेषणे अंगस्य इका वा विशेषः अस्य इति रूपेण यङा तु धातु विशेषमाणे अथवा धातुना वा यङ् विशेषः नास्ति इत्यर्थः। तात्पर्यं वर्तते यत् उभयथापि प्रत्ययग्रहण परिभाषया तदन्त विधि संभवात् अत्र धातु रूपः यः यङ् इति असंभवात् अत्र यगन्तम् यगन्तः यः धातुः इत्येव रूपेण तत्र स्वरूपं स्यात्। उभौ प्रधानं यदि नात्र दोषः अथ उभौ प्रधानं भवतः यदा उभयत्र एतद् प्रधानता वर्तते यङ् धातोः परस्परेण विशेषण विशेष भावः नास्ति समुच्चयेन तु कार्यं विधीयते। पुत्रपत्योरनन्तरस्य यङः धातोश्च तत्र वाराही पुत्रः इत्यत्रापि इत्यादौ भविष्यति न तु लोलूया पतिः इत्यादौ धातोः व्यवधानात् ततश्च सामर्थ्यात् धातुग्रहणस्य उत्तरार्थैव अनुवृत्तिः अत्र करणीया अत्र तु न करणीया। तथा प्रसार्येत तु वाक्पतिस्ते इति वार्तिकांशः तथा सति वाक्पतिः वाक्पुत्रः इत्यादौ सम्प्रसारणार्थं प्राप्नोति अत्र सम्प्रसारणं स्यात्। यतो अत्र यङ् वर्तते तस्य च लोपः भवति। उच्यते एवं तर्हि धातु प्रकरणस्य इह न स्थानमिति निश्चयः। धातु प्रकरणस्य इह स्थानं नास्ति इति कृत्वा एष निश्चयः क्रियते यत्र अयं विषयः धातु विषयकः नास्ति इत्यर्थः। अवश्यम् आत्वार्थं धातु ग्रहणं कर्तव्यम्। आदेश उपदेशे असित् इत्यत्र इत्यनेन आत्वार्थम् अत्र धातु ग्रहणं कर्तव्यम्। किन्तु इह मा भो गोभ्यां गोभी नौभ्यां नौभि इत्यत्र तदात्मं न स्यात् इत्यपि तत्र विचारणीयं भवति। आत्वार्थं यदि कर्तव्यं तत्रैव एतत् करिष्यते। उपदेशे यदेजन्तं तस्य चेत् आत्ममिष्यते उद्देशो रूढिशब्दानां तेन गोर्न भविष्यति इति संपूर्णं वार्तिकं वर्तते। अर्थात् आत्वार्थं यदि तत्र कार्यं क्रियते आदेश उपदेशिति सूत्रेण आत्वार्थं यदि कर्तव्यं तत्रैव एतत् करिष्यते तर्हि तत्रैव एतस्य करणीयं स्यात्। उपदेशे यत् एजन्तं तस्य चेत् आत्मविष्यते। उपदेशे यत् एजन्तं तस्य आत्मं भवति। एवं उद्देशः रूढिशब्दानां अयम् उद्देशः रूढिशब्दानां वर्तते। तेन गोः न भविष्यति गो शब्दस्य तत्र आत्मं न भवति। तो एवं रूपेण अयं ग्रन्थः पाणियोरनार्षयोर्गुरुपोत्तमयोः शं गोत्र इति सूत्रं भगवता भाष्यकारेण वार्तिककारेण कैयटेन नागेशेन च सम्यक्तया व्याख्यातं वर्तते। अग्रे तावत् सूत्रं वर्तते गोत्रावयवात्। गोत्रावयवात् इति सूत्रस्य विषये पूर्वं काशिका दृष्ट्या विचारः करणीयः। गोत्रावयवात् इति सूत्रं यद् वर्तते तत्र अणियोरणार्षयो गुरुपोत्तमयोः शं गोत्रे इति सम्पूर्णमपि सूत्रम् अत्र अनुवर्तते।
तेन गोत्रावयवाः अर्थात गोत्राभिमताः कुलाख्याः पुणिक भुणिक मुखर प्रभृतयः ये शब्दाः सन्ति तेभ्यः गोत्रे भीतयोः अणियोः स्त्रियां शंग आदेशः भवति इत्यर्थः। अर्थात गोत्रावयवः ये शब्दः वर्तते कुलाख्याः वर्तन्ते तेषां कुलस्य विषये सिद्धिरस्ति एवं भूताः ये पुणिक भुणिक मुखर प्रभृतयः शब्दाः एतेभ्यः शब्देभ्यः विहितौ यौ अण् इति इय इति प्रत्ययौ तयोः स्थाने स्त्रियां शंग इति आदेशः भवति इति सूत्रार्थः भवति। अत्र अगुरुकोत्तमार्थम् आरम्भः। प्रश्नः भवति एतत् कार्यं तु पूर्वसूत्रेणैव स्यात् तर्हि किमर्थम् एतत् सूत्रमस्ति इति प्रश्नः जायते। अत्र ग्रन्थकारः कथयति अगुरुकोत्तमार्थं यस्य उपोत्तमं गुरु न भवेत् तदर्थमत्र वर्तते। अत्र विषयः वर्तते पौणिक्या भौणिक्या मौखर्या इति। एतानि त्रीणि उदाहरणानि अत्र दत्तानि सन्ति। अत्र पुणिक शब्दात् भुणिक शब्दात् मुखर शब्दात् अत्र पुणिकस्य अपत्यं स्त्री भुणिकस्य अपत्यं स्त्री मुखरस्य अपत्यं स्त्री इति अत्र विग्रहः। तत्र पुणिक भुणिक इत्यत्र नारायण अत्र गोत्रेण विषय गोत्र विषये अत्र पुणिकस्य अपत्यं गोत्रापत्यम् इति विग्रहे अत्र एवं भुणिकस्य गोत्रापत्यम् इति विग्रहे अत्र एकत्र अण् प्रत्ययः एकत्र मुखर इत्यत्र इय प्रत्ययः मौखरी भौणिक पौणिक इति भवति। तस्य स्थाने अनेन सूत्रेण शंग इति आदेशे कृते सति अनुबन्धादि लोपे तत्र अति इति अकारस्य इकारस्य च लोपे यसेति चैत्र क्षम्यतां यसेति चैत्र अकारस्य इकारस्य लोपे भौणिक्या पौणिक्या मौखर्या इति रूपं सिद्ध्यति। येषां तु अनन्तरापत्येऽपि इष्यते येषां तु अनन्तरापत्य यतो हि अपत्यं त्रिविधम् अनन्तरापत्यं गोत्रापत्यं युवापत्यं च। अत्र अनन्तरापत्य विषये गोत्रापत्य विषये तु कथितं पूर्वम् अत्र अनन्तरापत्य विषयेऽपि अत्र कार्यं भवति। देवदत्तस्य अपत्या स्त्री देवदत्त्या यज्ञदत्तस्य अपत्या देवदत्तस्य अपत्यं स्त्री देवदत्त्या दैवदत्त्या यज्ञदत्तस्य अपत्या स्त्री याज्ञदत्त्या एव रूपेण अत्र प्रश्नः सञ्जातः। ते क्रीड्यादिषु द्रष्टव्याः क्रीडादिविषये एते प्रयोगाः दर्शनीयाः भवन्ति इत्येव रूपेण काशिका ग्रन्थे प्रतिपादनं भवति एतस्य सूत्रस्य। वयं पश्यामस्तावत् कीदृशः विचारः एतस्मिन् सूत्रे भाष्यग्रन्थे समागतः। भाष्यकारस्तु पूर्वम् एतदेव पृच्छति एतत् सूत्रम् आवश्यकं न वा किमर्थम् एतत् सूत्रम् उपदिष्टं वर्तते भगवता पाणिनिना इत्येव प्रश्नः वर्तते। यो हि अवयवशब्दस्य अनेकर्थत्वात् अत्र सन्देहः भवति। गोत्रावयवात् इत्यत्र अवयव इति शब्दः गृहीतः वर्तते तर्हि अवयव इत्यनेन कस्य ग्रहणम् इति विषये प्रश्नः। गोत्रावयवात् विहितयोः अणियोः शंग भवति इति सूत्रार्थ इति पूर्वे प्रतिपादितम्। पृथग्भूता प्रधानैकदेशार्थत्वादपि अनेकशब्दस्य इति एव रूपेण अत्र विचारः जायते।
अग्रे भाष्यकारः प्रतिपादयति किमर्थम् इदमुच्यते तस्य तात्पर्यं गोत्रावयववाद गोत्रार्थम् अर्थात गोत्रावयवात् अगोत्रा गोत्रावयवात् यह प्रत्यय भवति सह अगोत्रार्थ गोत्र विषय न भवति गोत्रावयवात् अगोत्रार्थम भवति गोत्रावयवात् इत्युच्यते अणियोरनार्थ इति सूत्रेण गोत्रावयवात् भवति एतत् सूत्रं तु अगोत्रावयव विषये अतः उच्यते अगोत्रार्थः अयम् आरम्भः अर्थात अनन्तरापत्य विषये एतस्य प्रयोगः भवति गोत्रावयवः गोत्रात् पृथक् भूतः गोत्रं न भवति अत्र सप्तम्यर्थे अत्र सप्तमी वर्तते तेन गोत्रे अणियोः स्यङ् भवति गोत्र विषये अणियोः स्यङ् भवति गोत्रावयवादगोत्रार्थमिति चेत् तत् अनिष्टम् इति अत्र आक्षेपः भवति अत्र गोत्रावयवात् अगोत्रार्थम् इति उच्यते तर्हि अत्र अनिष्टं प्राप्नोति प्रश्नः भवति किम् अनिष्टं भवति इहापि प्राप्नोति आहिच्छत्री कान्यकुब्जी गोत्रावयवानर्थक्यस्य प्रसंगात् एषः अर्थः न स्वीक्रियते प्रश्नः भवति तर्हि एवं तर्हि गोत्रादेव गोत्रावयवात् प्रत्ययः गोत्रवाची शब्दः वर्तते यत् अत्रापि कश्चन दोषः आपतति यापि ये पूर्व सूत्रे गोत्र ग्रहणम् अनर्थकं प्रसज्येत इति प्रतिपाद्यते अत्र किमस्ति अत्र इहापि प्राप्नोति आहिच्छत्री कान्यकुब्जी इत्यत्रापि प्रसंगः स्यात् अर्थात् अत्रापि प्रत्ययविधानं स्यात् उच्यते एवं तर्हि तो एवं अग्रे तावत् विचारः प्रवर्तते एवं तर्हि गोत्रादेव गोत्रावयवात् अर्थात अत्र यथा घृतावयवः घृतं भवति एवं गोत्रावयवोऽपि गोत्रं भवति इति प्रश्नः स्यात् उच्यते एतस्मिन् विषये एतद् विषये उच्यते गोत्रादिति गोचेत् वचनानार्थक्यम् अत्र गोत्रः स्यात् तर्हि वचन इति शब्दः यः वर्तते तत्र वचनस्य एतस्य अनर्थकत्वस्य गोत्रादि चेत् वचनम् अनर्थकत्वं सिद्धं गोत्रे पूर्वेण गोत्रवाचिनः शब्दात् पूर्वसूत्र अणियोरनार्षौ इति सूत्रेणैव तत्र सिद्धं तर्हि एतत् सूत्रं किं करोति अतः एतत् सूत्रं गोत्रावयवात् इत्येव कथितं वर्तते इदं तर्हि प्रयोजनगुरुपोत्तमः इत्युच्यते अगुरुपोत्तमार्थः अयम् आरम्भः वर्तते अगुरुपोत्तमार्थम् इति चेत् सर्वेषाम् अवयवत्वात् सर्वप्रसङ्गः अगुरुपोत्तमार्थम् इति उच्यते तर्हि सर्वेषाम् अवयवत्वात् सर्वेषाम् अवयवो भवति अतः सर्वत्र प्राप्नोति 88 ऊर्ध्वरेतसां ऋषीणां बभूवुः तत्रागस्त्याष्टमैः ऋषिभिः प्रजनोऽभ्युपगतः अत्र भाष्यकारः कथयति पूर्वसमये 88 ऊर्ध्वरेतसां ऋषीणां बभूवुः अर्थात ऊर्ध्वरेतसां ऋषीणां पूर्वं 88 ऋषयः तस्मिन् समये आसन् तत्र अगास्त्याष्टमैः अगस्त्यः अष्टमः येषां तैः अगस्त्याष्टमैः ऋषिभिः प्रजनः अभ्युपगतः सृष्टि क्रिया प्रक्रिया तत्र स्वीकृतः तत्र भवतां यत् अपत्यं तानि गोत्राणि भवतां तो अत्र एतद् विषये उच्यते
अगुरुपोत्तमार्थम चेत् सर्वेषाम् अवयवत्वात् सर्वत्र प्राप्नोति 88 सहस्राणि ऊर्ध्वरेतसां ऋषीणां बभूवुः तत्र अगास्त्याष्टमैः ऋषिभिः प्रजनः अभ्युपगतः। प्रजनानां सृष्टि प्रक्रिया तत्र अभ्युपगता स्वीकृता। तत्र भवतां यद् अपत्यं तानि गोत्राणि, तत्र भवतां तेषां ऋषीणां यत् अपत्यं तानि गोत्राणि भवन्ति। अतोऽन्ये गोत्रावयवाः, अर्थात् अनन्तरापत्याः गोत्रापत्याः युवापत्याः ते तु तत्र अपत्याः भवन्ति, गोत्रावयवाः भवन्ति, गोत्राणि भवन्ति। अतः अन्ये गोत्रावयवाः ततः उत्पत्तिः ततः उत्पत्तिः प्राप्नोति तच्च अनिष्टम्। तस्मात् न अर्थः अनेन योगेन गोत्रावयवात् सूत्रस्य तत्र आवश्यकता नास्ति, स्वतः एव गोत्रावयवेषु तत्र प्रवृत्तिः स्यात्, अतः एतत् सूत्रम् अनावश्यकम् इति प्रतिपादयति अत्र भाष्यकारः। एतद् विषये अग्रे उच्यते कथम येभ्यः अगुरुपोत्तमेभ्यः इष्यते। तो ये एवं भूताः शब्दाः ये अगुरुपोत्तमाः सन्ति तेभ्यः कथम अत्र शङ् इति आदेशः स्वीक्रियते। तो सिद्धं तु रौढ्यादिषु उपसंख्यानात्, सिद्धमेतत् कथं रौढ्यादिषु उपसंख्यानात्, रौढ्यादिषु उपसंख्यानं कर्तव्यम्। के रौढ्यादयः येषाम् अत्र उपख्यानं कर्तव्यं भवति। तो एतद् विषये उच्यते सिद्धं तु रौढ्यादिषु उपसंख्यानात्। कथं सिद्धमेतत् रौढ्यादिषु उपसंख्यानात्, रौढ्यादिषु उपसंख्यानं कर्तव्यं। के पुनः रौढ्यादयः। तो एवं उच्यते के पुनः रौढ्यादयः, उच्यते क्रौड्यादयः एव रौढ्यादयः भवन्ति। एतद्विषये भारद्वाजीयाः ये विद्वांसः ते कथयन्ति सिद्धं तु कुलाख्येभ्यो लोके गोत्राभिमताभ्यः इति। अर्थात् इयं धारा तत्र सिद्ध्यति यत् अत्र भरद्वाजीयाः ये वर्तन्ते ते पठन्ति यत् सिद्धं तु कुलाख्याभ्यो लोके गोत्राभिमताभ्यः, कुलाख्याभ्यः गोत्राभिमताभ्यः लोके तु सिद्धं, कुलाख्याभ्यः लोके गोत्राभिदिभ्यः एतेषां तत्र एवं अत्र प्रतिपादितम्। अग्रे तावत् तत्रैव उच्यते भारद्वाजीयः सिद्धं तु कुलाख्याभ्यो लोके गोत्राभिमताभ्यः कुलाख्याभ्यः अत्र सिद्धं भवति। सिद्धमेतत् कथं कुलाख्या लोके गोत्रावयवाः इत्युच्यन्ते। ये कुले भवाः भवन्ति ते एव गोत्रावयवाः, तर्हि कुलाख्याः ये सर्वे ते गोत्रावयवाः कथयन्ते। अथवा गोत्रावयवाः को भवितुमर्हति इति। कः गोत्रावयवः भवितुमर्हति उच्यते यः गोत्राद् अवयुतः वर्तते स एव। कथम अवयुतः वर्तते, यः अनन्तरः दैवत्या यागदत्तस्य रूपं यस्य तत्र स्वीकृतिः वर्तते तत्र भवितुमर्हति तेव उक्त्वा तत्र एवं विचार्यते। तो इत्थं कस्य गोत्रात् अवयुतः यः अनन्तरः स एव गोत्रावयवयुतः भवति, अन्यः न भवति। एवं यः अनन्तरः देवदत्ता तस्मिन् विषये अत्र प्रवृत्तिः स्यात् इत्येव उक्त्वा अत्र एतत् सूत्रं सम्पूर्णम् इत्थम् अयं विचारः सञ्जातः एतस्मिन् सूत्रे। अद्य अत्रैव विरम्यते। पूर्वदिने यत् सूत्रम् अग्रे वर्तते तस्य विषये चर्चा भविष्यति। जयतु संस्कृतं, जयतु भारतम्।